डियो एन् डन् त्रिंशच्चत्वारिंशदः ब्राह्मणे संज्ञायां डन् इति प्रत्ययः भवति पश्यतु ब्राह्मणग्रन्थानां संज्ञार्थकप्रत्ययः भवति मनोरमां पश्यामः मनोरमायां किमपि अस्ति वा इति तत्र किमस्ति सूत्रार्थः अस्ति तत्र मनोरमायां 34 तदस्य परिमाणम् इत्यर्थे परिमाणिनि किं भवति ब्राह्मणे वाच्ये इति ब्राह्मणग्रन्थः ब्राह्मणे वाच्ये 43 डन् प्रत्ययः स्यात् ब्राह्मणं नाम वेदेषु मन्त्रव्यतिरिक्तः भागः संहिता अस्ति खलु मन्त्रभागः नाम संहिता इत्युच्यते संहितां विहाय अपरभागः ब्राह्मणग्रन्थः इति ब्राह्मणः तर्हि कथं भवति डप् प्रत्ययः भवति चेत् तत्र पश्यतु 30 अध्यायः परिमाणं येषां ब्राह्मणानाम् इत्यर्थे डप् प्रत्ययः डन् प्रत्ययः भवति 30 अध्यायाः परिमाणम् अस्य येषाम् अस्य न बहुवचनमस्ति येषाम् इति ब्राह्मणानाम् येषां ब्राह्मणानाम् इत्यर्थे 30 शब्दात् डन् प्रत्ययः भवति डन् प्रत्यये अ अवशिष्यते डित्व सामर्थ्यात् टि लोपः भवति तर्हि 30 आदिवृद्धि भवति डन् अस्ति नित् अस्ति तर्हि 30 इति रूपं भवति इति प्रातिपदिकं भवति प्रातिपदिकात् पुनः नपुंसकलिङ्गमस्ति प्रथमा बहुवचनं तत्र प्रक्रिया भवति तर्हि 30 इति रूपं भवति यदा वनानि इव 30 इति रूपं भवति धूमागम इत्यादिकं सर्वं भवति इत्यर्थः तत्र एवमेवं 40 इति रूपमपि भवति 40 शब्दादपि एवमेवं भवति 40 डन् भवति 40 आ भवति तत्र डित्वात् तत्र टिलोपः भवति 40 आदिवृद्धि 40 इति रूपं भवति 40 इति प्रातिपदिकम् 40 इति प्रातिपदिकात् नपुंसकलिङ्गे प्रथमा बहुवचने 40 इति रूपं भवति 40 इति 40 तदस्य परिमाणम् इति विषयः अत्र इदानीं समाप्तः तदर्हति इति अग्रिमः विषयः तदर्हति इति विषये अग्रिमं सूत्रं तदर्हति सामान्यं तदर्हति इति तद्धिताः इति प्राप्तुं योग्यम् इति अर्हति इति प्राप्तुं योग्यम् इत्यर्थे द्वितीयान्तशब्देभ्यः तद् इत्यनेन किं ज्ञातव्यं तद् इत्यनेन द्वितीयान्तशब्देभ्यः इति अवगतम् द्वितीयान्तशब्देभ्यः किं भवति तत् द्वितीयान्तेभ्यः ठञ्ञाति प्रत्ययः भवति यथाविहितं प्रत्ययः भवति अर्हति इत्यस्य योग्यः भवति इत्यर्थे अकर्मकत्वात् तदिति द्वितीया न स्यात् इत्युच्यते इति तु द्वितीयान्तादेव प्रत्ययः इति अस्तु तत्र लब्धुं योग्यो भवति इत्यर्थे द्वितीयान्तात् ठञादयः स्युः इत्यर्थः लब्धुं योग्यः भवति इत्यर्थे द्वितीयान्तात् ठञादयः प्रत्ययाः भवन्ति यदि केवलं योग्यः भवति इत्यर्थे वदति चेत् योग्यः भवति इति अकर्मकक्रिया भवति योग्यः भवति इति अकर्मकः अस्ति अकर्मकः भवति चेत् तद् द्वितीयान्तं न भवति अकर्मकः भवति चेत् द्वितीयं न भवति खलु तर्हि अकर्मकः भवति चेत् द्वितीयान्तशब्दः न भवति इति कृत्वा तत्र किञ्चित् विशिष्टं विवरणं दत्तं लब्धुं योग्यः भवति इत्यर्थे इति लब्धुं योग्यः भवति इत्यर्थे लब्धुं योग्यः भवति इत्यर्थे द्वितीयान्तात् ठञादयः प्रत्ययः पश्यतु श्वेतछत्रम् अर्हति इति श्वैतछत्रिकः अर्थात् श्वेतछत्रं लब्धुम् अर्हति इत्यर्थे
श्वेतच्छत्रं लब्धुमर्हति इत्यर्थे। श्वेतच्छत्रमर्हति इत्युक्ते श्वेतच्छत्रं लब्धुमर्हति, लब्धुं योग्यः इत्यर्थः। श्वेतच्छत्रं लब्धुं योग्यः इत्यर्थे किं भवति? तत्र श्वेतच्छत्रशब्दात् ठक्। श्वेतच्छत्रमिति तद् केवलम् एक वैट् कलर् छत्रं प्राप्नोति न, तद् एक प्रिविलेज् अस्ति। अर्थात् यदा रेड् कार्पेट् इति प्रयोगः अस्ति खलु, रेड् कार्पेट् इव। रेड् कार्पेट् इत्युक्ते किं? तद् एक विशिष्टमस्ति। रेड् कार्पेट् इति तस्य वस्तुतः रूढिः अस्ति। तस्य कृते रेड् कार्पेट् अस्ति इत्युक्ते तस्य अत्यन्तं महत्त्वपूर्णं बहु मूल्यवत् स्वागतमस्ति इत्यर्थः। तस्य रेड् कार्पेट् इति उच्यते। तद्वदस्ति श्वेतच्छत्रम् इति। श्वेतच्छत्रमपि तादृश किञ्चित् विशिष्टं स्वागतम् इति तस्य, तदर्थं योग्यः इति। यदा राज्ञां कृते इत्यादीनां कृते राज्ञाम् इत्यादि प्रयोगे ततः भवति श्वेतच्छत्रमिति। तर्हि श्वेतच्छत्रम् अर्हति इत्यर्थे श्वेतच्छत्रशब्दात् ठक् प्रत्ययः, ठक् प्रत्ययस्य इक आदेशः किति च इति आदिवृद्धि श्वैतच्छत्रिकः, श्वैतच्छत्रिकः इति रूपं भवति। श्वेतच्छत्रशब्दं श्वेतच्छत्रशब्दात् ठक् कित् अस्ति ठक्, तेन कारणेन आदिवृद्धि श्वै भवति। श्वैतच्छत्र इक शैतच्छत्रिक इति भवति। विषयस्य अनुवर्तनम् अग्रिमं सूत्रे। अग्रिमसूत्रं किमस्ति? अग्रिमसूत्रमस्ति किं? छेदादिभ्यः नित्यम् इति। छेदादिभ्यः नित्यम्। नित्यशब्दः आभीक्ष्ण्य अर्थे अस्ति अत्र। आभीक्ष्ण्यम्, आभीक्ष्ण्यं नाम पौनःपुन्येन वारं वारम् इत्यर्थे आभीक्ष्ण्यशब्दस्य प्रयोगः वारं वारम् इत्यर्थे भवति। नित्यशब्दस्य अर्थः अस्ति पौनःपुन्यार्थे भवति आभीक्ष्ण्यं, वारं वारम् इत्यर्थः। छेदादिगणः, छेदादिगणे छेदादिशब्दाः भवन्ति। तत्र छेद, द्रोह, दोह, नर्ति, कर्ष, तीर्थ, संप्रयोग, विप्रयोग, प्रयोग, विप्रहर्ष, प्रेषण, संप्रश्न, विकर्ष, प्रकर्ष, विराग, विरंगञ्च। विराग विरंगं च। तत्र एतेभ्यः शब्देभ्यः छेदादिशब्देभ्यः नित्यमर्हति इत्यर्थे प्रत्ययाः भवन्ति। प्रत्ययाः भवन्ति इत्यर्थः। पौनःपुन्येन यदा कानिचन सस्यानि भवन्ति, तस्य किं करणीयं? तस्य वर्धननिमित्तं सर्वदा तस्य छेदनं करणीयं भवति। तस्य छेदनं करणीयं भवति, तदा तस्य भवति। तदेव छेदं नित्यमर्हति। छेदं नित्यमर्हति इति छैतिकः। यदा उदाहरणत्र वेतसः, बास्, तत्र बाम्बू, केन् इत्यादिकं तत् करोति, तस्य तत् छेदनं करणीयं भवति। तस्य छेदं नित्यमर्हति। कारणं यदा छेदं करोति चेत् तद् वर्धते, छेदं करोति चेत् वर्धते, अन्यथा न वर्धते इति तादृश अस्ति। छिन्नप्ररूढत्वात् इति, छिन्नप्ररूढत्वात् इति तत्र उक्तं। छिन्नप्ररूढत्वात् इत्युक्ते तद् यदा छेदः क्रियते तर्हि तद् अग्रे वर्धेत, अन्यथा सः न वर्धेत इति तादृशं भवति। तत् सस्येषु भवन्ति तादृश सस्यानि भवन्ति। यदा एकवारं तत् छेदनं करोति तर्हि अग्रे इतोपि वर्धेत, तथा भवति। तर्हि अत्र वेदसः छैदिकः। छेदशब्दात् छेदं नित्यमर्हति इत्यर्थे छेदशब्दात् ठक् प्रत्ययः। ठक् प्रत्यये इकादेशे पौनःपुन्यार्थे अस्ति। ठकादेशे ये ठक् इक अन्य सर्वं भवति। आदिवृद्धि, तत्र आदिवृद्धि भवति चेत् छैतिक इति शब्दः भवति। छैतिकः एतस्य एकं गणसूत्रमस्ति। विराग विरङ्गं च
विराग विरंगम च द्वितीयान्त विराग प्रातिपदिकात् नित्यम् अर्हति इत्यर्थे ठक् प्रत्ययः भवति। तस्य सन्नियोगेन विरंग शब्द विरंग आदेशः अपि भवति। तत्र विराग विरंगम च विराग शब्दात् ठक् प्रत्ययः भवति। विकल्पेन विरंग आदेशः अपि भवति। तेन वैरागिकः इत्यपि रूपं भवति, वैरंगिकः इत्यपि रूपमस्ति। विराग शब्दस्य स्थाने किं भवति? विरंगम इति एकं रूपं भवति। विरंगम इति नित्यम् अर्हति इत्यर्थे ठक् प्रत्ययः भवति विराग शब्दात्। तस्य सन्नियोगेन विरंग आदेशः अपि भवति। तेन किं भवति? वैरागिकः इत्यपि रूपं भवति, वैरंगिकः इत्यपि। विरागं नित्यम् अर्हति इति। यथा वैराग्यं वैराग्यस्य अधिकारी, यः वैराग्यस्य अधिकारी भवति सः विरागं नित्यम् अर्हति। वैरागी वैरागिकः सन्यासी तादृशः। विराग शब्दात् ठक् प्रत्यये वैरागिकः इति शब्दः। विरंगादेशे वैरंगिकः। विरंगादेशे विरंग ठक् भवति, वैरंग इक वैरंग। शीर्षच्छेदात् यच्च शीर्षच्छेदात् यच्च एवमेव शिरच्छेदं नित्यम् अर्हति। अस्माकं शिरच्छेदः नास्ति, एतदपि सस्यानां विषये भवति। आम्, अन्यथा तादृश नित्यं तु शिरच्छेदं कर्तुं वयं तु रावणाः न। एकशिरः गच्छति चेत् सत्वरम् अपरशिरः भवति, प्रतिदिनं कर्तयितुं शक्नोति इति न भवति। शिरच्छेदं नित्यम् अर्हति इति लघु लघु सस्यानि भवन्ति। यदा वयं गृहे तुलसी इत्यादिकं भवति तस्य शिरच्छेदं कुर्मः, पुनः तत्र आगच्छति एवं। तदेव शिरच्छेदं नित्यम् अर्हति इति अर्थे किं भवति? तर्हि शीर्षच्छेदाद्यच्च इति भवति। शीर्षच्छेद्यः इति तत्र शीर्षादेशः भवति। शीर्षच्छेदाद् यत् अर्हति इत्यर्थः। द्वितीया समर्थ शीर्षच्छेद प्रातिपदिकात् तत्र किं भवति? शिरच्छेदं नित्यम् अर्हति इत्यर्थे शीर्षच्छेद्यः इति शब्दः। यत् प्रत्ययः भवति, यत् प्रत्ययः, यच्च यत् ठक् इति प्रत्ययद्वयं। तत्र ठक् प्रत्यय संयोगेन शिरस् इत्यस्य स्थाने शीर्ष आदेशः अपि निपातितः अस्ति। शिरस् शब्दस्य स्थाने शीर्ष शब्दः तत्र पश्यतु, तदेव यट्ठकोः संयोगेन शिरसः शीर्षभावः निपात्यते। शिरसः शीर्षभावः तत्र कथं? तत्र शीर्षच्छन्दसि इति छन्दस्यैव वस्तुतः शीर्षच्छन्दसि इति छन्दस्यैव शिरसः शीर्षादेशः भवति। लोके न भवति सामान्यतः, लौकिकप्रयोगेषु तथा नास्ति। परन्तु आचार्यः वदति अत्र शीर्षादेशविधानात् कथमिह शीर्षादेशः? तर्हि यट्ठकोरिति संनियोगेन तत्र शिरसः शीर्षभावः निपात्यते इति निपातितः शब्दः अत्र। अन्यथा एवं वेदे प्रयोगः भवति। अस्तु, कथं भवति तत्र? शीर्षच्छेदं नित्यम् अर्हति इत्यर्थे शीर्षच्छेद शब्दाद् यत् प्रत्ययः शीर्षच्छेद्यः इति रूपं भवति एकम्। ठक् प्रत्यये इक आदेशे आदिवृद्धौ शीर्षच्छेदिकः इति अपरं रूपम्। तावदेव अस्ति। दण्डादिभ्यो यत् इति अग्रिमं सूत्रम्। तत्र दण्डादिभ्यो यत् अर्हति इत्यर्थे दण्डादिगणः अस्ति। दण्डमर्हति दण्ड्यः, वधमर्हति वध्यः इत्यादि शब्दाः भवन्ति। दण्डादिगणः दण्ड, मुसल, मधुपर्क,
कष अर्ध मेघ मेधा उदक वध युग गुहा भाग इभ भंग एते शब्दाः दण्डादिगणपठित शब्दाः। एतेभ्यः शब्देभ्यः किं भवति? एभ्यः यत् स्यात्। दण्डादिगणपठित शब्देभ्यः दण्डादिगणपठित शब्देभ्यः यद् इति भवति, यत् स्यात्। तर्हि किं भवति? द्वितीय समर्थ दण्डादि प्रातिपदिकेभ्यः अर्हति इत्यर्थे यत् प्रत्ययः स्यात् इत्यर्थः। ठक इत्यस्य अपवादः। दण्डमर्हति इत्यर्थे दण्डमर्हति इत्यर्थे दण्ड्यः दण्ड्यः दण्डमर्हति इत्यर्थे दण्ड्यः। पुनः अपरमस्ति किम्? सम्मानमर्हति यः अर्घमर्हति इत्यर्थे अर्घ्यः सम्मानमर्हति। अर्घः सम्मानम्। वधमर्हति इत्यर्थे वध्यः वध यत्। पात्राद् खन्न च अग्रिमं सूत्रम्। पात्राद् खन्न च पात्र शब्दाद् द्वितीया समर्थ पात्र शब्दाद् खन् प्रत्ययः स्यात्। चकार ग्रहणेन यत् प्रत्ययः अपि भवति। पात्र इति अत्र पात्रं नास्ति, पात्रं प्राप्तमर्हति। पात्रमर्हति इत्युक्ते तस्य किमपि पात्रविशेषं प्राप्नोति इत्यर्थः। तत् प्राप्तुं योग्यः इत्यर्थः नास्ति। अत्र पात्रं नाम परिमाणम् अस्ति, कश्चन परिमाणवाचकः शब्दः। पात्रमर्हति इत्युक्ते पात्रपरिमाणं किमपि प्राप्तुमर्हति सः, तावदेव पात्रं। तर्हि यत् तत्र के खन्न प्रत्ययः भवति चेत् इय आदेशः भवति। इय आदेशः ह्रस्व इय आदेशः भवति। पात्र खन्न पात्र इय पात्रीय। यत् प्रत्ययः भवति चेत् पात्र्यः। एकं तु पात्र्यः इति भवति, अन्यत् तु पात्र्यः इति भवति। कडंकर दक्षिणाच्छ चकार ग्रहणात् यत् प्रत्ययः। छ प्रत्ययः अपि भवति, यत् प्रत्ययः अपि भवति। शब्दद्वयं। कडंकर शब्दः दक्षिण शब्दः, दक्षिणा। एतेभ्यः शब्देभ्यः तृतीया समर्थ कडंकर दक्षिणा एताभ्याम् अर्हति इत्यर्थे क्रमशः न उभयमपि भवति। छ प्रत्ययः अपि भवति, यत् प्रत्ययः अपि भवति। कडंकरीयः गौः। कडं करोति इति विग्रहे अतएव निपातनात् खच्। कडंकरं माषमुद्गादि काष्ठमर्हति इति कडंकरीयो गौ। कडंकरं नाम किमस्ति भो? कडंकरः नाम तत्र यदा एक अर्थः अस्ति कडंकरः इति कडंकरम् अर्हति। भुसा भुसा इति अर्थः। यदा माषमुद्गादि, अन्यथा तस्य अपरः अपि अर्थः। यदा माषमुद्गादिकं यदा धान्यादिकं वयं पक्वानन्तरं यदा कर्तयति तस्य अवशिष्टं भवति खलु, तस्य अवकरः भवति खलु। तस्य यदा धान्यानाम् अवकरः भवति तद् खादति इति कडंकरः। तद् कडंकरमस्ति। तद् अर्हति यः इत्यर्थे कडंकरं माषमुद्गादि काष्ठं। कडंकरं नाम माषः मुद्गः, तस्य काष्ठम् इति तत् पक्वानन्तरं तस्य तत्र यद् सस्यं भवति खलु, शुष्कं सस्यं भवति खलु, तत् सस्यं कडंकरं। तद् खादति गौः वृषभाः इत्यादयः तद् खादन्ति। तेन कारणेन तदर्हति। कडंकरम् अर्हति इति कडंकरीयः गौः, कडंकर्यः।
छ प्रत्ययः भवति चेत् इ आदेशः कडङ्करीयः इति रूपम् यत् प्रत्ययः भवति चेत् कडङ्कर्यः इति रूपम् दक्षिणामर्हति इति दक्षिणीयः दक्षिणामर्हति इति छ प्रत्ययेसि इ आदेशे दक्षिण ईय यस्यति चैति अकारलोपे दक्षिण ईय दक्षिणीय यत् प्रत्यये दक्षिण्यः इति रूपं भवति सूत्रद्वयमस्ति निमिषद्वयेन एतत् सूत्रद्वयमपि वदामि यदा समाप्तं भवति तस्मिन्नेव विषये अस्ति समानार्थः प्रकरणं समाप्तं भवति स्थालीबिलात् इति अग्रिमं सूत्रम् स्थालीबिलात् स्थालीबिल शब्दः स्थालीबिल इत्युक्ते तण्डुलाः स्थालीबलीयाः स्थालीबिलमर्हन्ति इत्यर्थे स्थालीबिल शब्दात् छ प्रत्ययः भवति यत् प्रत्ययः च तदर्हति इत्यर्थे द्वितीय समर्थ स्थालीबिल इति प्रातिपदिकं तस्मात् अर्हति इत्यर्थे छ प्रत्ययः अपि भवति यत् प्रत्ययः अपि भवति स्थालीबिलीयाः तण्डुलाः यदा स्थालीबिलीयाः इत्युक्ते चावल इत्यादिकं पक्तुं योग्यं पात्रविशेषः पाकयोग्याः इत्यर्थः स्थालीबिल्याः स्थालीबिल्याः इति तत्र किं भवति यः स्थालीबिल्याः इति स्थालीबिलमर्हन्ति यदा यद् पात्रविशेषः नास्ति चावलेव वस्तुतः चावल धान्यं तदेव अस्ति यद् पक्तुं योग्यम् इत्यर्थे पक्तुं योग्यम् अभवत् तादृश चावल तदेव स्थालीबिलीयाः तण्डुलाः छ प्रत्यये स्थालीबिलीयाः यत् प्रत्यये स्थालीबिल्याः स्थालीबिल इति शब्दः छ प्रत्ययः छ प्रत्ययस्य ईय आदेशः छ प्रत्ययस्य ईय आदेश इंटरनेट डिस्कनेक्ट अस्तु दृश्यते अन्तिमं तत्र प्रकरणं सूत्रं यज्ञर्त्विभ्यां घखञौ इति अग्रिमं सूत्रं यज्ञर्त्विभ्यां घखञौ इति यज्ञर्त्विभ्यां घखञौ प्रत्ययद्वयं यथासंख्यं स्तः किं किं यथासंख्यं के शब्दाः तदर्हति इति विषयः तत्र के शब्दाः भवन्ति यज्ञशब्दः तदनन्तरं ऋत्विज इति शब्दः यज्ञशब्दात् खप ऋत्विज शब्दात् खञ् प्रत्ययः यज्ञमर्हति अथवा ऋत्विजमर्हति यज्ञमर्हति इत्यर्थे यज्ञीयः इति रूपम् यथासंख्यं स्तः इति उक्तम् एवं यज्ञमर्हति इति यज्ञीयः ऋत्विजमर्हति इति आर्त्विजीनः इति आर्त्विजीनः इति रूपं भवति आर्त्विजीनः इति कथं भवति यज्ञस्य अधिकारी यज्ञमर्हति इति यज्ञशब्दात् खप् प्रत्ययः इय आदेशः अन्त्यवर्णलोपः तत्र किं भवति यज्ञीयः भवति
आर्त्विजीनः इति कथं भवति? यज्ञस्य पुरोहितः भवितुम् अधिकारः यस्य अस्ति सः यजमानः इत्यर्थे ऋत्विजम् अर्हति इत्यर्थे ऋत्विज इति शब्दात् खञ् प्रत्ययः, खञ् प्रत्ययस्य ञकारः लोपः, ख प्रत्ययस्य ईन आदेशः, ऋ इति शब्दस्य वृद्धि, तर्हि ऋ आर् भवति, ऋ आर् भवति चेत् आर्त्विज इति भवति, आर्त्विज ईन आर्त्विजीन इति शब्दः भवति, आर्त्विजीन। आर्त्विजीनः इति शब्दः भवति। एवं रज्ञर्तुभ्यां तत्कर्मार्हति इति उपसंख्यानम् इति अस्तु तद् तत्कर्म अर्हति इत्यर्थे अर्थात् यज्ञ इति कर्मम् अर्हति अथवा ऋत्विजं वा अर्हति इत्यर्थे अत्र तत्र अर्थः तत्र उपसंख्यान यज्ञर्तुभ्यां तत्कर्म अर्हति इति उपसंख्यानम् इति तत्र वार्तिकम् यज्ञ अनन्तरं ऋत्विज शब्दात् कर्म तत्कर्म कर्तुं योग्यम् इत्यर्थे ख प्रत्ययः खञ् प्रत्ययः च भवति अर्थात् तेन किं भवति यज्ञं कर्तुं योग्यः देशः इत्यर्थेपि यज्ञीयः देशः इति प्रयोगः भवति तत्र तथा अपि अर्थः भवति यज्ञं कर्तुं योग्यं स्थानं तत्कर्म अर्हति इति स्थानम् इत्यर्थेपि किं भवति यज्ञीयः देशः पुनः यज्ञं ऋत्विजं कर्तुं योग्यः ऋत्विक् तत्कर्म अर्हति इत्यर्थे आर्त्विजीनः ऋत्विक् इत्यर्थे तद्भवति इति आर्हीयाणां ठकादीनां द्वादशानां पूर्णो अवधिः इति उक्तम् अर्थात् ठकादि द्वादश प्रत्ययाः अत्र आगताः एते पूर्णाः जाताः इति आर्हीय प्रकरणम् अत्र समाप्तम् आर्हीय प्रकरणं तदर्हति इति अन्तिमं तेन कारणेन तदर्हति तत् पूर्वोक्तं न तदर्हति इति पर्यन्तम् एतत् प्रकरणं भवति इति तदार्हीय प्रकरणम् इदानीम् अत्र समाप्तम् इदानीं ठञधिकारे कालाधिकार प्रकरणम् आरभते अत्र कालाधिकार प्रकरणं वयं श्वः कुर्मः अहम् एवं पश्यामि किञ्चित् श्वः इदानीं श्वः अहम् एवम् एक ब्रेक् स्वीकरोमि श्वः कारणं मम इदानीम् अमेरिका राज्ये अद्य अनन्तरं श्वः च परश्वः च दिनत्रयात्मकम् अस्माकम् अद्य न अस्माकं रात्रौ तद् शिबिरं भवति तत्र दिनत्रयस्य एकं शिबिरमस्ति तत् शिबिरे अहमपि तत्र शिक्षकः अस्मि तेन कारणेन मम रात्रौ तत्र पाठनीयं भवति मम व्याख्यानमस्ति रात्रौ 2 वादने अद्य तेन कारणेन प्रातःकाले तद् मया 5 घण्टा वा 4 घण्टाः मम वर्गाः भवन्ति रात्रौ तेन तद् तेषां दिने शिबिरं भवति खलु तेन दिने शिबिरं भवति इति एकः वर्गः मम रात्रौ अस्ति पुनः मम संस्कृतस्य प्रमोशन् संस्कृतप्रचारः कथम् इति विषये प्रातःकाले 4 वादने व्याख्यानमस्ति तर्हि आहत्य रात्रौ 1 वादनतः मया 5 वादनपर्यन्तं जागरणं करणीयं भवति एतदर्थम् अद्य तेन कारणेन अहं पश्यामि अद्य पुनः प्रातःकाले पुनः वर्गं कर्तुम् अहं तावत् स्टामिना नास्ति मम निद्रा अपि भवति किञ्चित् तेन अहं पश्यामि वयं तेन कारणेन अहम् एतत् शीघ्रं समापितवान् अद्य एतत् प्रकरणं समापितवान् एक प्रकरणान्त ब्रेक् अहं ददामि श्वः परश्वः यथा पूर्वम् अस्माकं 6:30 सोमवासरे वयं मिलामः तर्हि भवन्तः श्वः सम्यक्